This video is sponsored by Buy Mode mobile shopping app. Buy Mode shopping app. गुरुश्लोकाः गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुदेवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः ज्ञानश्लोकाः ज्ञानश्लोकाः आङ्गिकं भुवनं यस्य वाचिकं सर्ववाङ्मयं आहार्यं चन्द्रतारादि तं नुमः सात्विकं शिवम् भूमिदेवी श्लोकाः समुद्रवसने देवी पर्वतस्तनमण्डले नाट्यं करिष्ये भूदेवी पादाघातं क्षमस्व मे विष्णुशक्ति समुत्पन्ने चित्रवर्णे महीतले अनेकरत्नसम्पन्ने भूमिदेवी नमोस्तुते। This video is sponsored by Buy Mode mobile shopping app. Buy Mode.